पतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवलिनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च भरतं वन्दे शिवं शङ्करम् ॐ मृत्युञ्जयाय रुद्राय निलकण्ठाय शम्भवे अमृतेशाय नमस्ते सुभगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय श्रीकाकिकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमान् महादेवाय नमः ॐ नमः शम्भवाय च मयोपवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिरोधराय च ॐ निरम्बकं यजामहे सुगन्धिं पुष्टिवर्दनं पूर्वारुपमेव बन्दनान् मृत्योन्मुक्ष्य मामृतान् नागेन्द्रभाराय त्रिलोचनाय तस्माकराय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै न नमः शिवाय